श्रीभगवानुवाच इमं विवस्वते योगम् प्रोक्तवानहमव्ययम् विवस्वान्वनवे प्राह मनुरिक्ष्वाकवे ब्रवी एवं परम्परा प्राप्तम् इमम् यो गो नश त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूलीले व्यतीतानि जन्मानि तव चार्जुना तान्यहं वेद सर्वाणि न त्वम् वेथ परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिम् स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य त्मानम् सृजाम्यहम् परित्राणाय साधूना विनाशाय च दुष्कृताम् धर्म सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् तत्त्वतः मेति सोऽर्जुना वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूतामद्भावमागताः ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम् मम वर्त ोके सिद्धेर्भवति कर्मजा चातुर्वर्ण्यम् मया सृष्टम् गुणकर्म विभागशः प्रस्य कर्तारमपि माम् विद्यकर्तारमव्ययम् न माम् कर्माणि हिम्पन्ति न मे कर्मफले स्पृहा मां योभिजानाति कर्मभिर्न स बध्यते एवम् ज्ञात्वा कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात्त्वम् पूर्वैः कृतं कृतम् किम् कर्म किमकर्मेति कवयोऽप्य मोहिताः तत्ते कर्म प्रक्ष्यामि यज्ञात्वा मोक्षसे शुभा कर्मणो ह्यपि बोधव्यम् बोद्धव्यम् च विकर्मणः अकर्मणश्च गहना कर्मणो गतिः कर्म कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तकृत् स कर्म कृत यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ध्यानार्दिदग्धकर्माणम् तमाहु पण्डितम् बुधाः त्यक्त्वा किञ्चित् करोति सः चित्तात्मा त्यक्त सर्वपरिग्रहः शारीरम् केवलम् कर्म कुर्वन्नाप्नोति किल्बिषम् यद्वृत्शालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रम् प्रविलीयते ब्रह्मार्पणम् ब्रह्म ब्रह्माग्नौ ब्रह्मणा बुधम् ब्रह्मैव तेन गन्तव्यम् ब्रह्म कर्म समाधिना दैवमेवापरे यज्ञम् योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञम् यज्ञेनैवोपजुह्वति ोत्रादीनेन्द्रियाणि संयमाग्निषु जुह्वति शब्दादीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदि

नियताहाराः प्राणाप्राणेषु जुह्वति सर्वे केते यज्ञविदो यज्ञशपित यज्ञशिष्टामृतभुजो या ब्रह्म सनातनम् श्रेयान् द्रव्यमयाद्यज्ञा ज्ञानयज्ञः परम् तप सर्वम् कर्माखिलम् पाठ ज्ञाने परिसमाप्यते तद्विधि प्रणिपातेन परिप्रश्नेन सेवया उपदेशन्ति ते ज्ञानम् निन सत्त्वदर्शिनः यज्ञात्वा न पुनर्मोऽहम् एवम् यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथोमयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेणैव वृजिनम् सन्तरिष्यसि यथैधांसि समिद्धोऽग्निः भस्मसात् ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा पवित्रमिह विद्यते तत् योगसंसिद्धः कालेनात्मनि विन्दते श्रद्धावान् लभते ज्ञानम् कर्परः संयतेन्द्रियः ज्ञानम् लब्ध्वा पराम् शान्तिम् अचिरेणाधिगच्छति अग्नश्चाश्रद्धधानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न ना परो न संशयात्मनः योगसन्न्यस्त कर्माणम् ज्ञानसञ्चिन्न संशयम् न कर्माणि निबधन्ति धनञ्जय तस्मादज्ञानसम्भूतम् हृसञ्ज्ञानासीनात्मनः चित्वैरम् संशयम् योगम् आदिष्टोतिष्टभारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानयोगो नाम चतुर्थोऽध्यायः